अदृश्यम् अव्यक्तं परयुपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ताशतचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवर्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येययोगेन माध्वायन्तम् उपासते तेषामहं समाधातुं मृत्युसंसारसागरात् भवामि पार्थ मय्यावेशितचेतसाम् मय्येव मनः आधत्स्व मयि बुद्धिं निवेशय निवसस्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तसमाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातुं धनञ्जय।